जुलै 2025 मासे अस्माकं कैलासमानसरोवरयात्रा काठ्माण्डु नेपालदेशात् आरब्धा। नेपालदेशे अनेके रमणीयस्थानानि दृष्टवन्तः स्म। प्रारम्भे पोखरा नगरीं गतवन्तः। अत्र हिमालयशृङ्गाणां दर्शनम् अस्मान् मोहयामास। ततः पर्वतसङ्ग्रहालयं दृष्टवन्तः, यत्र गिरिशृङ्गारोहणस्य इतिहासः प्रकटितः। गुप्तेश्वरगुहायाम् अवतीर्य शिवलिङ्गं द्रष्टुं लब्धवन्तः स्म। अस्माकं मनांसि प्रसादेन पूरितानि। फेवालेके शान्तजले अन्नपूर्णाशृङ्गस्य प्रतिबिम्बं दत्तम्। काल्बाराही मन्दिरे भगवत्यै आरतीं कृतवन्तः। अथ जाम्सं नगरं प्राप्तवन्तः स्म। दण्डकी नदीं दृष्टवन्तः, या प्रचण्डवेगेन शिलां छित्त्वा स्वमार्गं निर्माति। मुक्तिनाथमन्दिरे प्रार्थनां कृतवन्तः। जनकपुर्यां सीतामातुः जन्मभूमिं दृष्टवन्तः। पाटनदर्बारे पुरातनानि मन्दिराणि, रम्याणि च प्राङ्गणानि दृष्टानि। डोलेश्वरमहादेवं दृष्टवन्तः, यः केदारनाथस्य अङ्गम् इति प्रसिद्धः। भक्तपुरं गत्वा प्राचीने काले प्रवेशे इव अनुभवः। जलनारायणं ददृशुः स्म, यः सरसि शयनं करोति। नेपालगञ्जं प्राप्तवन्तः, यत्र पर्वतारोहणाय सज्जताः स्मः। सिमीकोटं गत्वा एषः पर्वतीयप्रदेशः अस्माकं हिमालयारोहणस्य प्रवेशद्वारं बभूव। मार्गे अनेके गिरिशृङ्गाणि पारितानि। ततः राक्षसतालं दृष्टवन्तः, यः शुष्कतटे स्थितः मौनं बिभ्रत्। मानसरोवरे पवित्रस्नानं कृतवन्तः स्म। यमद्वारे आगत्य कैलासपरिक्रमा आरब्धा। परिक्रमा प्रारब्धा, प्रत्येकः पादः प्रार्थनारूपः। कैलासस्य प्रथमदर्शनं विस्मयं जन्मापयत्। परिक्रमायां शरीरं श्रान्तं, किन्तु आत्मा उत्कण्ठया उत्फुल्ला। अन्ते सर्वे वयम् आनन्देन शान्त्या च पूरिताः। अस्माकं सम्पूर्ण कैलासमानसरोवरयात्रा संक्षेपेण एव अत्र प्रदर्शिता। प्रत्येकस्य दिवसस्य विशेषवर्णनं पृथक् वीडियो रूपेण अहं योजयिष्यामि। धन्यवादः।